वेदस्य तत्त्वमखिलं विनिवेदयन्तम् वेदान्तसारनिकरं प्रतिपादयन्तम् वेदस्य तत्त्वमखिलं विनिवेदयन्तम् वेदान्तसारनिकरं प्रतिपादयन्तम् काञ्चीस्थशङ्करमठं परिमण्डयन्तम् काञ्चीस्थशङ्करमठं परिमण्डयन्तम् श्रीचन्द्रशेखरगुरुं प्रणमामि सन्तम् श्रीचन्द्रशेखरमहं प्रणमामि सन्तम्। ऐक्यं विधातुमिह भारतमाश्रयन्तम् मैत्री प्रचारमनसा परिकल्पयन्तम् ऐक्यं विधातुमिह भारतमाश्रयन्तम् मैत्री प्रचारमनसा परिकल्पयन्तम् सत्कामकोटिमठमद्य विभूषयन्तम् सत्कामकोटिमठमद्य विभूषयन्तम् श्रीचन्द्रशेखरमहं प्रणमामि सन्तम् श्रीचन्द्रशेखरमहं प्रणमामि सन्तम्। वर्षेऽधुना शततमेऽपि तपश्चरन्तम् देशस्य सर्वशुभसञ्चयमामनन्तम् वर्षेऽधुना शततमेऽपि तपश्चरन्तम् देशस्य सर्वशुभसञ्चयमामनन्तम् सिद्धस्य योगयुतमासनमाप्तवन्तम् सिद्धस्य योगयुतमासनमाप्तवन्तम् श्रीचन्द्रशेखरमहं प्रणमामि सन्तम् श्रीचन्द्रशेखरमहं प्रणमामि सन्तम्। भाषासु संस्कृतमथा परवाक्यतत्त्वम् वक्तुं च वेत्तुमनिशं परिपारयन्तम् भाषासु संस्कृतमथा परवाक्यतत्त्वम् वक्तुं च वेत्तुमनिशं परिपारयन्तम् वाणी प्रचारण सरस्वती नामवन्तम् वाणी प्रचारण सरस्वती नामवन्तम् श्रीचन्द्रशेखरमहं प्रणमामि सन्तम् श्रीचन्द्रशेखरमहं प्रणमामि सन्तम् श्रीचन्द्रशेखरमहं प्रणमामि सन्तम् श्रीचन्द्रशेखरमहं प्रणमामि सन्तम् प्रणमामि सन्तम् प्रणमामि सन्तम् प्रणमामि सन्तम् प्रणमामि सन्तम्।